न मन्त्रं नो यन्त्रं तदपि च न जाने स्तुतिमहो। न चाह्वानं ध्यानं तदपि च न जाने स्तुतिकथाः। न जाने मुद्रास्ते तदपि च न जाने विलपनं। परं जाने मातः त्वदनुसरणं क्लेशहरणं। विधेरज्ञानेन द्रविणविरहेणालसतया। विधेया शक्यत्वात् तव चरणयोर्याच्युतिरभूत्। तदेतत् क्षन्तव्यं जननि सकलोद्धारिणि शिवे। पुत्रो जायेत क्वचिदपि कुमाता न भवति। पृथिव्यां पुत्रास्ते जननि बहवः सन्ति सरलाः। परं तेषां मध्ये विरलतरलोऽहं तव सुतः। मदीयोऽयं